जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्तेषु निलिल्युरध्वराः तस्मै नमः कारणसूकराय ते रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देवयदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हि रोमस्वाज्यं दृशि त्वं घृषु चातुर्होत्रम् सृक्तुण्ड आसीत् स्रुव ईशनासयोः इडोदरे चमसाः कर्णरन्ध्रे प्राशित्रमस्ये ग्रसने ग्रहास्तु ते यच्चर्वणन्ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदशिरोधरं त्वं प्रायणीयोदयनीयदमुष्ट्रः जिह्वाप्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हि ते सोमस्तुरेतः सवनान्यवस्थितिः संस्थाविभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिः त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलमन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावितज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधर भूस्सभूधरा यथावनान्निःसरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दता धृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधाः कश्रद्दधीतान्यतमस्तव प्रभो रसाङ्गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयम् विधुन्वता वेदमयन्निजं वपुः जनस्तपः सत्यनिवासिनो वयम् सटाशिखोद्धूतशिवाम्बुबिन्दुभिः विमृज्यमाना भृशमीशपाविताः स वै बतभ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः यद्योगमायागुणयोगमोहितम् विश्वं समस्तं भगवन् विदेहिशम् विश्वं समस्तं भगवन् विदेहिशम्।